करारविन्दे न पदारविन्दम् मुखारविन्दे विनिवेशयन्तम् वटास्य पात्रास्य पुटे शयानम् बालं मुकुन्दं मनसा स्मरामि श्रीकृष्ण गोविन्द हरे मुरारी हे नाथ नारायण वासुदेव जिह्वे विवस्वामृतमेत देव। जीवन विज्ञान यो प्रयोगशालातिर बिजी भएकोले मैले क्लास लिन पाइनँ गुरुवर। म आजबाट फेरि जोइन भएँ। हुन्छ हजुर। अनि बिचको मेरो कुरो अलिअलि छुट्यो। मैले केही एक दुईवटा सोध्न पर्ने भएको छ गुरुवर आज। मलाई अर्थहरू शब्दको अर्थहरू बुझ्न पर्ने भएर मैले उ गरेँ। 1 मिनेटको समय लिएँ मैले। हुन्छ हुन्छ हजुर। अनि मैले प्रश्न राखिहालेँ हजुर। अरू आउनुभन्दा अगाडि नि सिद्धि भनेको के हुन्छ गुरु? सिद्धिको अर्थ? सिद्धिको अर्थ सम्पन्न। सिद्धिको सम्पन्न कुनै पनि कुरा फलित हुनु। हजुर। अनि कैवल्य भनेको के हो गुरु? कैवल्य भनेको मोक्ष। मोक्ष हजुर। अनि परमानन्द भनेको? परमानन्द भनेको आत्मिक आनन्द। आत्मिक आनन्द हजुर। आत्माको सबैभन्दा उपल्लो स्थिति। हजुर। परम पद भनेको? परम पद भनेको भगवत पद। भगवत पद हजुर। यहाँ आज गरेको अवस्था हजुर। परम पद। अनि मुक्ति र मोक्ष भनेको त त्यही अन्तर्गत परेको होइन हजुर? एउटै कुरो हो मुक्ति र मोक्ष। अनि कर्मबन्धन भनेको? कर्मबन्धन भनेको हजुर जागिर घर प्रपञ्च व्यापारमा अल्मलिएर आत्मालाई बिर्सिनु। आत्मबिर्सिनु मात्रै हजुर। आत्मबिर्सिनु। अनि तपस्या सेवा दान त्याग निष्काम भाव पुण्य भनेको त बुझिहालेँ हजुर मैले। परम जीवन। अनि यो पुरुषार्थ र चतुर्विद्या भनेको के हजुर? चतुर्विद्या होइन, पुरुषार्थ चतुष्टयम भनेको धर्म अर्थ काम मोक्ष। धर्म अर्थ काम मोक्ष हजुर। अनि यो चतुष्टय भनेको साधन चतुष्टय भनेको? नमो नमः। साधन चतुष्टय भनेको चाहिँ गुरु? साधन चतुष्टय भनेको हजुर। साधन चतुष्टय भनेको मुमुक्षुता हजुर हजुर। अनि वैराग्यम हजुर। अघि मैले के पो भने? पुरुषार्थ चतुर्विध थियो हजुर। अघि भनेको पुरुषार्थ चतुष्टय हो हजुर। अब आयो साधन चतुष्टय। हजुर हो हजुर। साधन चतुष्टय भनेको विवेक चूडामणिमा छ है हजुर। त्यो भन्दा मोक्षको अवस्था भयो हजुर। मुमुक्षुता अनि नित्यानित्य वस्तु विवेक। तपाईले त यो त ठुला ठुला प्रश्न कहाँबाट भेटेर लिएर आउनुभयो प्रभु? हामीलाई चाहिँ आज यो होमवर्क छ गुरुवार यहाँ जीवन विज्ञानमा। ए होमवर्क पो गराउँदै हुँदो रहेछ। यसको अतिरिक्त शुल्क लाग्छ है तपाईँको? नजानेर होइन भयो हजुर। यहाँ त लाटो भइहाल्छ। अब यो त एक एकवटा वेदान्त पढ्नुपर्छ। नित्यानित्य वस्तु विवेक, इहा मूत्र फल भोग विराग, समाधि षट्क सम्पत्ति भन्छ साधना चतुष्टय हो। त्यति चाहिँ मलाई यहाँ लेखेर हालिदिनु पर्यो हजुर। अनि म यताको होमवर्क गर्छु, त्यतातिर डिस्टर्ब गरिदिनु है। अहिले हामी कक्षामा छिर्यौँ, भरे तपाईँले यी कुरा गर्नु होला ल। ए हस् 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 गुरुवर हस्। अस्तु अस्तु। कक्षायाः समय सञ्जातः। पठामि संस्कृतं नित्यं
वदामि संस्कृतं सदा ध्यायामि संस्कृतं सम्यक् वन्दे संस्कृतमातरम् संस्कृतस्य प्रसाराय नैजं सर्वं ददाम्यहम् संस्कृतस्य सदा भक्तो वन्दे संस्कृतमातरम् संस्कृतस्य कृते जीवन् संस्कृतस्य कृते यजन् आत्मानमाहुतं मन्ये वन्दे संस्कृतमातरम् आत्मानमाहुतं मन्ये वन्दे संस्कृतमातरम् नमो नमः। प्रवेश गरिसक्नुभएका साथीहरूले माइक अफ गर्दै जानुहोला। अद्यतन अस्माकं आन्तर्जालिक्यां संस्कृत सम्भाषण कक्षायां भवतां सर्वेषां हार्दं स्वागतं विद्यते। वयं प्रतिदिनमिव अद्यापि अस्माकं कक्षायां समुपस्थिताः स्मः। यः अत्र काष्ठमण्डपे तत्र वृष्टिः सामवर्तकः समागतः तत्र इति कारणेन अस्माकं अत्र परिसरे विद्युतः अभावः सञ्जातः, तेन कक्षायां कश्चित् अवरोधः समुत्पन्नः। तदर्थं क्षन्तव्योऽस्मि अहं नितरां। भवन्तः अभ्यासं कृतवन्तः, पूर्वपठितानां पाठानां गृहकार्यादिकं कृतवन्तः इति अहं भावयामि। गतकक्षायां वयं तत्र अन्ते शरीर अङ्गानां नामानि, शरीरे अस्माकं अङ्गानि सन्ति, तेषाम् अङ्गानां नामानि भवन्तः चित्रपदकोशम् अपि पठन्ति इदानीं, तस्मात् पुस्तकात् अपि पठितवन्तः। तथा च अस्मिन् प्रसङ्गे अपि अहं कश्चित् दर्शितवान् आसम्, एतद् भवन्तः दृष्टवन्तः। तत्पश्चात् एकं सुभाषितं वयं तत् पठितवन्तः। मनुष्यजीवने अस्माकं कतिपयदोषाः सन्ति। मनुष्ये स्वाभाविकरूपेण अस्मासु दोषाः भवन्ति। तेषां दोषाणाम् अपसारणं वयं कथं कर्तुं शक्नुमः, तेषां दोषाणां निराकरणं कृत्वा वयं जीवने सुखिनः प्रभवामः, साफल्यं प्राप्स्यामः इति विषये अत्र एकः श्लोकः पठितः आसीत्। अद्य अग्रे अहं नेतुम् इच्छामि। अत्र एकं कार्यं विद्यते। अत्र अस्य कोष्ठस्य उपयोगं कृत्वा भवन्तः शरीर अङ्गानां नामानि लेखितुं शक्नुवन्ति। उपरि चित्रे यानि नामानि अत्र प्रदर्शितानि सन्ति, समीचीनम्। एतानि एव नामानि अत्र कोष्ठे सन्ति। भवन्तः कियत् पठितवन्तः, कियत् ध्यानं दत्तवन्तः इत्येतदर्थम् एषा परीक्षारूपेण अयं तत्र कोष्ठः प्रकल्पितः विद्यते। तपाईहरुको परीक्षाका लागि तत्र उपरि भवन्तः पठन्ति, अत्र कार्यं कुर्वन्ति। समीचीनम्। उपरि पठित्वा अत्र कार्यं करणीयम्। अत्र कानि कानि अङ्गानि अत्र उल्लिखितानि सन्ति इति भवन्तः गृहकार्यरूपेण अपि कर्तुं शक्नुवन्ति। इदानीं कक्षायाम् अपि कश्चित् लघु अभ्यासः कर्तुं शक्यते। समीचीनम्। यथा अत्र वदन्ति वा किं किम् अस्ति अङ्गानां नामानि वक्तुं शक्नुवन्ति भवन्तः? आं गुरु। शिरः, शिरः, केशः, केशः, मुखं, कर्णः, ललाटः, युवकः, ललाटः, उदरं, कटिः, पादौ, नासिका, कपोलः, स्कन्धः, कण्ठः, भुजः, वक्ष्यः, अङ्गुली। एतत् सर्वमपि अस्ति वा अत्र? भवती शीघ्रतया उक्तवती, अन्ये न उक्तवन्तः, एकाकिनी उक्तवती। अस्तु, अत्र कार्यम् अस्ति, एतदेव अस्ति। उपरि चित्रं दृष्ट्वा यो चित्र राम्रो हेरेर यिनै शब्दहरू यहाँ खोज्नु होला, यो गृहकार्यं। ल, अग्रे अहं नयामि। अस्ति नूतनः पाठः। आज केही नयाँ पाठ हजुरहरूलाई म यो सङ्ख्या अभ्यास, सङ्ख्यायाः अध्ययनम् अद्य वयं कुर्मः। गुरु, अस्य अहम् एकः प्रश्नः पृच्छामि। पृच्छतु। गुरु, यो महोदयलाई हिजो हामीले अस्ति गर्दाखेरि यहाँ बस्नु भनेर जुन भनेका थियौँ घरमा अतिथि आउँदाखेरि, अनि अन्तिमको अवस्थामा चाहिँ बाहिर धेरै गर्मी छ, भित्र गएर बसौँ शीतलमा भन्दाखेरि चाहिँ अत्र बहु घरमा अस्ति
अँ, अनि भित्रलाई के भन्ने गुरु? भित्र जाउँ भन्दाखेरि अन्तः अन्तः गृहस्य अन्तः गच्छामः प्रविशामः आगच्छति अन्तः भित्र बहिः बाहिर ल अगाडि आउँछ पनि हजुर हुन्छ। अन्तः भित्र बहिः बाहिर गृहस्य अन्तः गृहात् बहिः। अस्तु सङ्ख्यां पश्यन्ति सर्वे दृष्टिपथम् आगच्छति। तपाईँले देख्नुभयो यो चित्रलाई एकदमै ध्यान दिनु होला। यो ठुलो पाठ छ आजको र यो प्रत्येक अङ्कलाई अब हामी स्क्रिन सेयर भएकै छैन भएको छैन र छैन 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 गुरु। अघिदेखि हामी त्यतिकै हेर्दैछौँ ओहो यो ल हम त तवान यो मैले भएन कि मेरो जोइन भएन गुरु। टिष्ठ होइन होइन चिन्ता कसैकोमा भएको छैन हजुर अबुद्धवा इदानीं आम् हुँदैछ। अबुत अस्ति दृश्यते द्रष्टुं आम् शक्नुमः गुरु। दृश्यं शक्नुमः गुरु सम्यक् रूपेण दृश्यते आं समीचीनं रूपेण अस्तु द्रष्टुं शक्नुमः अस्तु अत्र पश्यामः सङ्ख्या संस्कृतमाध्यमेन वयं नेपालीमा 1 2 इति तत्र वदामः संस्कृतेन एकम् अहं पठामि ध्यानेन भवन्तः शृण्वन्तु त्यो चाहिँ रट्नुपर्छ है ल गुरु मेरोमा भएन नि स्क्रिन सेयर के भयो हजुर पिन गर्नु न फेरि त्यो एकचोटि सेयर भएको स्क्रिनलाई पिन गर्नु न हुन्छ उपायम गरौँ त अरियालजी तपाईँ जस्तो बुद्धिजीवी मान्छेले केही उपाय गर्नु पर्यो अस्तु एकम द्वे माइक अफ गर्नु म भन्छु उच्चारण गरेर दोहोऱ्याउनु ल घरमा सुनिने गरी स्पष्टम एकम द्वे त्रीणि चत्वारि पञ्च षट् सप्त अष्ट नव दश एकादश द्वादश त्रयोदश चतुर्दश पञ्चदश षोडश सप्तदश अष्टादश नवदश विंशतिः एकविंशतिः द्वाविंशतिः त्रयोविंशतिः चतुर्विंशतिः पञ्चविंशतिः षड्विंशतिः सप्तविंशतिः अष्टाविंशतिः नवविंशतिः त्रिंशत् एकत्रिंशत् द्वात्रिंशत् त्रयस्त्रिंशत् चतुस्त्रिंशत् पञ्चत्रिंशत् षट्त्रिंशत् सप्तत्रिंशत् अष्टात्रिंशत् नवत्रिंशत् चत्वारिंशत् एकचत्वारिंशत् द्विचत्वारिंशत् त्रिचत्वारिंशत् चतुश्चत्वारिंशत् पञ्चचत्वारिंशत् षट्चत्वारिंशत् सप्तचत्वारिंशत् अष्टचत्वारिंशत् नवचत्वारिंशत् पञ्चाशत् एकपञ्चाशत् मसँगै भन्दै जानु है मया सह भवन्तः अपि वदन्तु माइक अफ गरेर है एकदम ठुलो स्वरमा पञ्चाशत् 50 एकपञ्चाशत् द्विपञ्चाशत् त्रिपञ्चाशत् चतुःपञ्चाशत् पञ्चपञ्चाशत् षट्पञ्चाशत् सप्तपञ्चाशत् अष्टपञ्चाशत् नवपञ्चाशत् षष्टिः एकषष्टिः द्विषष्टिः
त्रिषष्टिः चतुष्षष्टिः पञ्चषष्टिः षट्षष्टिः सप्तषष्टिः अष्टषष्टिः नवषष्टिः सप्ततिः एकसप्ततिः द्विसप्ततिः त्रिसप्ततिः चतुष्सप्ततिः पञ्चसप्ततिः षट्सप्ततिः सप्तसप्ततिः अष्टसप्ततिः नवसप्ततिः अशीतिः एकाशीतिः द्वलाई अनि या आदि है द्व्याशीतिः द्व्याशीतिः त्र्याशीतिः चतुराशीतिः पञ्चाशीतिः षडशीतिः सप्ताशीतिः अष्टाशीतिः नवाशीतिः नवतिः एकनवतिः द्विनवतिः त्रिनवतिः चतुर्नवतिः पञ्चनवतिः षण्णवतिः सप्तनवतिः अष्टनवतिः नवनवतिः शतं विहाय भोक्तव्यं कोटिं त्यक्त्वा हरिं भजेत्। शतं पर्यन्तम् उक्तवन्तः। इदानीं पुनः क्रमेण एकः जनः 10 पर्यन्तं वदति। हजुरहरू उच्चारण गर्नु होला। अहं शृणोमि कसरी उच्चारण गर्नुपर्छ स्पष्टम। एकजनाले 10 संख्यासम्म भन्ने, फेरि विश्राम गर्ने, अनि अर्कोले भन्ने है। एवं रीत्या अस्तु। कः वदति आदौ? अरियालजी वदति प्रारम्भे। अस्तु। 1 2 3 4 5 6 7 8 9 10। उत्तम। अब याद पनि गर्दै जाउँ है। यो कक्षाभरिमा आज 100 सम्म याद भइसक्यो। अग्रे। एकादशः द्वादशः त्रयोदशः चतुर्दशः पञ्चदशः तत्र विसर्ग नास्ति। एकादश द्वादश त्रयोदश चतुर्दश पञ्चदश षोडश सप्तदश अष्टादश नवदश विंशति अष्टादश विंशतिः। अग्रे वदन्तु। एकविंशतिः द्वाविंशतिः त्रयोविंशतिः चतुर्विंशतिः पञ्चविंशतिः षड्विंशतिः सप्तविंशतिः अष्टाविंशतिः नवविंशतिः त्रिंशत् एकत्रिंशत् द्वात्रिंशत् त्रयत्रिंशत् चतुर्त्रिंशत् पञ्चत्रिंशत् षड्त्रिंशत् सप्तत्रिंशत् अष्टत्रिंशत् नवत्रिंशत् चत्वारिंशत्। एकचत्वारिंशत् द्विचत्वारिंशत् त्रिचत्वारिंशत् चतुश्चत्वारिंशत् पञ्चचत्वारिंशत् षट्चत्वारिंशत् सप्तचत्वारिंशत् अष्टचत्वारिंशत् नवचत्वारिंशत् पञ्चाशत्। एकपञ्चाशत् क्रमेण वदन्तु। 2 जना बोल्न थाल्नुभयो। सबिना कोइराला वदतु आदौ। 50 एकपञ्चाशत् द्विपञ्चाशत् त्रिपञ्चाशत् चतुष्पञ्चाशत् पञ्चपञ्चाशत् षट्पञ्चाशत् सप्तपञ्चाशत् सप्तपञ्चाशत् अष्टपञ्चाशत् नवपञ्चाशत् षष्टिः। पुरुषोत्तम पंतजी। एकषष्टिः द्विषष्टिः त्रिषष्टिः चतुःषष्टिः पञ्चषष्टिः षट्षष्टिः सप्तषष्टिः
अष्टषष्टिः नवषष्टिः सप्ततिः अनि द्विसप्ततिः त्रिसप्ततिः चतुस्सप्ततिः पञ्चसप्ततिः षट्सप्ततिः सप्तसप्ततिः अष्टसप्ततिः नवसप्ततिः अशीतिः एकाशीतिः द्वयशीतिः त्रयशीतिः चतुर्शीतिः पञ्चाशीतिः त्रशीतिः चतुराशीतिः चतुरशीतिः पञ्चाशीतिः षडशीतिः सप्ताशीतिः अष्टाशीतिः नवाशीतिः नवतिः नवति सरोज नेपाल वदतु सरोज एकनवतिः द्विनवतिः वदतु वदतु देवीजी वदतु निर्मला विष्ट देवीजी एकनवतिः द्विनवतिः त्रिनवतिः चतुर्नवतिः पञ्चनवतिः षण्णवतिः सप्तनवतिः अष्टनवतिः नवनवतिः शतं पुनः वक्तुं शक्यते अत्र अवधानं कुत्र अस्ति इत्युक्ते दशपर्यन्तं कश्चित् घनश्याम वर्य वदति वा अहं किञ्चित् विवरणं करोमि एकं द्वे गुरु विसर्ग चाहिँ यो अकारान्तमा चाहिँ नआउने अनि उता इकारान्तमा विसर्ग आएको छ त्यहाँ विभिन्न सूत्रहरू लाग्छ र लोप हुन्छ हो त्यस्तो विधान छ यसको सूत्रद्वारा विधान छुट्टै हुन्छ है पछि गुरु एकमलाई प्रथम पनि भनिन्छ हैन हजुर एकमलाई प्रथम पनि भनिन्छ प्रथम त्यो त अर्कै व्यावहारिक रूपमा हो तपाईले 1 2 3 भन्दा प्रथम 2 3 भन्नुहुन्न नि हो प्रथम चाहिँ पोजिसनमा हुने कुरा हो ल यहाँ संख्याको कुरो हो संख्या हो प्रथम चाहिँ स्थान हो तत् संख्या नास्ति ध्यानमत्र कुत्र यच्छन्तु इत्युक्ते एकं द्वे त्रीणि चत्वारि पञ्च षट् सप्त अष्ट नव दश एतावत् स्मरन्तु यति याद गरिसकेपछि यो अहिले सम्झिहालौँ है एकम द्वे त्रीणि चत्वारि पञ्च षट् सप्त अष्ट नव दश दश पुगिसकेपछि अब फेरि एका थप्दै जाने एकादश द्वादश त्रयोदश चतुर्दश पञ्चदश दश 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 नै आयो नि षोडश सप्तदश अष्टादश नवदश दश दश दशकै क्रम आयो हो पुनः विंशतिः 20 अब फेरि 1 2 नै आउँछ एकविंशतिः 21 विंशतिः 20 एकविंशतिः द्वाविंशतिः त्रयोविंशतिः चतुर्विंशतिः पञ्चविंशतिः षट्विंशतिः सप्तविंशतिः अष्टाविंशतिः नवविंशतिः यो एकम द्वे त्रीणि चत्वारि पञ्च षट् सप्त अष्ट नवलाई चाहिँ याद गरिहाल्नुभयो भने यही उता जान्छ विंशतिः एकविंशतिः त्रिंशत् एकत्रिंशत् द्वात्रिंशत् त्रयस्त्रिंशत् हुँदै यो एकम द्वे त्रीणि चत्वारि पञ्च षट् सप्त अष्ट नवकै अलिकति थोरै फेरबदल रूप जान्छ र उता लाग्छ है ध्यान दिनुभयो त्रिंशत् 30 भयो फेरि एकत्रिंशत् द्वात्रिंशत् त्रयस्त्रिंशत् चतुस्त्रिंशत् पञ्चत्रिंशत् षट्त्रिंशत् सप्तत्रिंशत् अष्टात्रिंशत् नवत्रिंशत् चत्वारिंशत् भएपछि यो 16 मा 10 भन्न मिल्दैन 16 मा 16 को लागि 16 छ नि त्यसलाई 10 भन्न मिल्दैन भन्न त मिल्छ तद् वक्तुं शक्यते परन्तु संख्याक्रमे न शक्यते अन्यत्र व्यवहारे शक्यते समीचीनं व्यवहारे शक्यते परन्तु गणनायां 16 इत्येव वाच्यं समीचीनं तस्य व्यवस्था आचार्यैः यथा कृतम् अस्ति आचार्याः यथा कृतवन्तः सन्ति तथैव वयमपि कुर्मः
अथवा व्यवहारे वक्तुं शक्यते 10 पञ्च अपि वक्तुं शक्यते 15लाई होइन व्यवहारे शक्यते परन्तु संख्याक्रमे गणनाक्रमे तथा न शक्यते। अत्र विशेष ध्यान एउटा कुरा गुरुदेव वदतु। अब यो बाट हामीले अब यो संस्कृत विज्ञान क्रममा धेरै पटक गुरुदेवबाट चाहिँ सनै सनै भन्ने शब्द उच्चारण भएको सुनिन्छ। यसको अर्थ चाहिँ बिस्तारै बिस्तारै हो कि भन्ने हो आफै काटियो तर कति ठाउँमा चाहिँ बिस्तारै भन्दाखेरि त्यसको सन्दर्भ नमिल्ने हो कि जस्तो पनि लाग्ने कि म आफूलाई त्यस्तो लागेको। सनै सनै बिस्तारै मात्रै होइन त हजुर? बिस्तारै बिस्तारै व्यवहारेण बुध्यते नभए व्यवहारले बुझ्नुभयो नि यही हो ठिक बुझ्नु। सरी अनि तपाईले ठिक छ भन्नलाई के भन्नुहुन्छ? समीचीनम उत्तमम समीचीनम सम्यक। गुरु इदानीम भन्नुहुन्छ नि, यो इदानीम भनेको चाहिँ के हो नि? इदानीम अहिले वर्तमानमा इदानीम अहिले वदामः इदानीम संख्याम पठामः। गुरु एउटा प्रश्न, यो 6 मा कतै सर ड छ कतै सर त छ नि? त्यहाँ चाहिँ पाणिनीको सूत्र लाग्छ र जस्तो हुन्छ कतै कतै टको ड हुन्छ तल सूत्रहरू हुन्छन् कि त्यहाँ अष्टाध्यायीका तद विषय द्वय भन्ने के गुरु त्यसलाई? कसलाई हजुर? 82 एकम द्वय द्वे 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 एकम द्वे द्वे वदन्तु एवं ल द्वे द्वे भन्ने द्वे भन्ने एकम द्वे त्रीणि चत्वारि पञ्च षट् सप्त अष्ट नव 10 एकादश सजिलै 10 चतुर्दश पञ्चदश षोडश अष्टादश नवदश विंशतिः। गुरुदेव हजुर वदतु। त्यो अष्टादश छ, अष्टात्रिशत छ अनि 850 छ। त्यहाँ जाँदा अष्ट भएछ, त्योभन्दा अगाडि अष्टा आछ। के कारणले यो तत्र विकल्पेन भवति, तत्र सूत्रद्वारा यस्तो छ। यी संस्कृतका शब्दहरू नि एते सर्वे शब्दाः तत्र सूत्रैः सिद्ध्यन्ते। यी शब्दहरू सूत्रद्वारा सिद्ध भएका हुन्छन्। त्यहाँ व्याकरण शास्त्रका नियमहरू त्यसमा लागेका हुन्छन् अनि कहाँ कहाँ के हुने भन्ने नियम गरेको हुन्छ। त्यो बमोजिम रूप विन्यास हुन्छ यहाँनिर ल। अनि हाललाई यही रहेछ भन्ने बुझौँ। भोलि पर्सि सूत्रहरू पढेपछि विशिष्ट अध्ययनमा तद्विषय अवगन्तुं शक्यते। स्पष्टं? धन्यवाद। तत्र विभिन्न आदेशाः भवन्ति, तत्र आगमादिकं भवन्ति। तद्विषये जानीमः, चिन्ता मास्तु। इदानीं संख्यागणना हजुरहरू किं कर्तव्यं भवद्भिः? संख्यानां स्मरणं कुर्वन्तु। रट्ने एकदम 1 2 3 4। गृहे बालकाः सन्ति चेत् संस्कृतेन संख्यां पाठयन्तु। समीचीनं? मम पार्श्वे कियत् धनम् अस्ति, भवतः कोशे कियत् धनम् अस्ति वदन्ति वा? इदानीं भवतः गृहे कति द्वाराणि सन्ति, कति वातायनानि सन्ति, भवतः पार्श्वे कति पुस्तकानि सन्ति वदन्ति? वाक्यानि वदन्तु। इदानीं संख्यायाः प्रयोगं कुर्मः। वदन्ति वा? भवतः द्वारे 5 द्वाराणि सन्ति। मम गृहे 5 द्वाराणि सन्ति। मम गृहे 5 द्वाराणि सन्ति। गुरु यो 44 लाई के भन्छ? चतुष्वात हो आदि शरत छ हो त्यो है। 44 तत्र सप्ताहे कति दिनानि भवन्ति? वेदाः 4 सन्ति। वेदाः 4 सन्ति। उत्तमं। वेदाः 4 सन्ति। सप्ताहे कति दिनानि भवन्ति? मासे कति दिनानि भवन्ति वदन्ति वा? 7 दिनानि भवन्ति। 7 दिनानि। 12 भवन्ति। 12मा
आसन भवति। अस्तु मासे कति दिनानि मासे भवन्ति? चतुर्दश द्वादश एकमासे एकमासे त्रिशत दिनानि एकस्मिन् पक्षे कति दिनानि भवन्ति? सप्ताहे पञ्चदश पञ्चदश कृष्णपक्षे 15 दिवस भवति। 15 दिनानि भवन्ति। अस्तु त्रिमासे कति दिनानि भवन्ति? मासे 90 दिनानि भवन्ति। रुद्राः कति सन्ति? रुद्राः कति सन्ति? रुद्राः एकादश रुद्रा कति नक्षत्राणि सन्ति वदन्ति वा? सप्तविंशतिः नक्षत्राः सन्ति। अष्टादश पुराणानि सन्ति। कति पुराणानि? अष्टादश पुराणानि आनन्देन क्रमेण वदन्तु। संख्यामा ध्यानम् अत्र संख्याको प्रश्न सोद्धा कति इति भवति पूर्वं समीचीनं। कति दिनानि, कति नक्षत्राणि, कति जनाः भवति। नेपालीमा पनि कति जस्ताको जस्तै आएको संस्कृतबाट ल। किम खादति किम पश्यति हुन्छ भने संख्या उत्तर आउने बेलामा चाहिँ कति जनाः, कति दिनानि, कति भवनानि, काष्ठमण्डपे कति गृहाणि सन्ति, वने कति वृक्षाः सन्ति, कति नक्षत्राणि सन्ति, कति पुराणानि सन्ति, कति तलाः सन्ति, अष्टादश पुराणानि सन्ति, कति योगिन्यः सन्ति, चतुष्षष्टि योगिन्यः सन्ति। चतुष्षष्टि योगिन्यः सन्ति। कति संवत्सराः भवन्ति जानन्ति? न जानन्ति। कति संवत्सराः भवन्ति जानन्ति? एकोविंद षण्णवतिः कोटयो अष्टौ लक्षाणि त्रिपञ्चाशत् त्रियाधिकामं शतसंवत्सरे। नीरज कण्डेल गुरुजी यो पाठहरू अगाडि लेखे हुन्छ नि। अस्तु अस्तु। यो 51लाई के भने एक 51 भनेको हो। 51 पठितवन्तः। इदानीम् अग्रे गच्छामि। अहं स्वयं दर्शयित्वा भवन्तः तस्य अङ्कान् वदन्तु, संस्कृतेन वदन्तु। शक्नुवन्ति? म सङ्ख्या देव हजुरहरूले भवन्तः संस्कृतेन वदन्तु। जानन्ति? जानामि। अस्तु ल स्वाध्यायं कुर्वन्तु। कति सन्ति इति लिखन्तु। कति सन्ति इति लिखन्तु। द्वौ हस्तौ शिरः। एक रात्रे 4 प्रहराः सन्ति भन्न मिल्छ। एकः शिरी, एकः शिरः शक्यते। शिरः, द्वे नासिकाः, एकनासिका, अस्तु। अत्र संख्यायाम् एकं लघु कार्यम् अवशिष्टं। समीचीनम्। अत्र पश्यन्तु ध्यानेन। संख्यामा संस्कृतभाषायां संख्यानामपि लिङ्गं भवति। संख्यानां लिङ्गं लिखन्तु। एकः बालकः, द्वौ एका बालिका,
एकम एकम फलम एका एका एकम एवं भवति। सामान्यतया 1 2 3 4 भनेर गन्ती गर्दा चाहिँ एकम द्वे त्रीणि चत्वारि समीचीनं, परन्तु व्यवहारे एक शब्दस्य प्रयोगं कुर्मः चेत् पुल्लिङ्गे एकः, स्त्रीलिङ्गे एकः बालकः, एकः युवकः, एकः कार्यालयः समीचीनम्, एकः चमसः, एका बालिका, एका सखी, एका माता, एका शिक्षिका, एका पुस्तिका एवं प्रकारेण। स्पष्टम्? एकं फलम्, एकं पत्रम्, एकं दिनम्, एकं भवनं समीचीनम्, एकं वनं एवं प्रकारेण भ्रमः समीचीनम्। इदानीं शिरः अस्ति, शिरः अत्र विसर्गः पुल्लिङ्गः, शिरः एक किं भवति? एका एका एकं किं भवति वदन्ति वा? एकं शिरः, एकः शिरः, एकः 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 एकं किं भवति? एकः शिरः, शिरः शब्दः अस्ति, शिरः शिरसि शिरांसि इति रूपं भवति, एकं शिरः भवति समीचीनं। नासिका इत्यत्र एका नासिका, एका नासिका, चित्रे द्वि आयो, अब द्विको अत्र पश्यामः, एकं चित्रे द्वे चित्रे लिङ्गे किं भवति? द्विको पनि लिङ्गभेद छ है। द्वौ बालकौ समीचीनं, द्वौ बालकौ, द्वे बालिके, द्वौ द्वेवौ हो, अथवा द्वे फले समीचीनं। पुल्लिङ्गे द्वौ, स्त्रीलिङ्गे द्वे, नपुंसकलिङ्गे द्वे। स्पष्टम्? इदानीं चित्रं चित्रे चित्राणि किं भवति? द्वे चित्रे गन्ति गर्दा गणनायाः समये एकं द्वे त्रीणि चत्वारि एवं सन् आनन्देन गणना कर्तव्या, परन्तु व्यवहारकाले द्वौ बालकौ, द्वे बालिके, द्वे फले समीचीनं। गुरु चित्रे अर्थानां किम् अस्ति? किं वदति? चित्रे शब्दको अर्थ के हुन्छ गुरु? पिता, पिताजी, बुवा, पितृशब्दस्य अर्थ। गुरुजी समीचीनं हामीले बुझ्यौँ भन्दा के भन्ने गुरु? आम् अवगतवन्तः, आम् बुद्धम्, अवगतं समीचीनम्, आम् अवगतम् इति। अस्तु अग्रे गच्छामि, अग्रे अरू पनि म भनिहालेँ प्रसङ्गमा, अहं वदामि। त्रिसङ्ख्या यत्र भवति, पुनः पश्यन्तु, त्रयः बालकाः, स्पष्टं? त्रयः, तिस्रः बालिकाः, त्यहाँको लिङ्गभेद बुझिहाल्नु है, सकिहाल्नु, यो पनि आजै भ्याउनु पर्छ। त्रयः बालकाः, त्रयः युवकाः, त्रयः पण्डिताः, हल्ला गरे त्यसलाई छेउमा राखेर पढाइहालौँ, हल्ला गर्ने केटाकेटी छेउमा राखेर संस्कृत पढाइहालौँ। अस्तु, त्रयः बालकाः, तिस्रः बालिकाः, अहं तिस्रः रोटिकाः, अहं तिस्रः रोटिकां खादामि एवं तिस्रः स्त्रीलिङ्गम् ल। तिस्रः महिलाः गच्छन्ति, तिस्रः बालिकाः खेलन्ति, अत्र त्रीणि फलानि स्पष्टं। त्रयः बालकाः, तिस्रः बालिकाः, त्रीणि फलानि स्पष्टम्। व्यवहारे परन्तु गणनायाम् एकं द्वे त्रीणि चत्वारि स्पष्टम्। अस्तु, पुनः
चत्वारः बालकाः चत्वारः वेदाः चत्वारः बालकाः चतस्रः बालिकाः कति बालिकाः खेलन्ति चतस्रः बालिकाः खेलन्ति चत्वारि फलानि खादामि चत्वारः चतस्रः चत्वारि समीचीनम् यति चारवटा मात्र यो अब पञ्चबाट किमपि नास्ति पञ्च बालकाः सन्ति पञ्च बालिकाः फलानि सन्ति लिङ्गभेद नास्ति एकं द्वे त्रीणि चत्वारि चतुः पर्यन्तं व्यवहारे लिङ्गभेदः एतावत् अवगच्छन्तु अस्तु वाक्यानि वदामः वा भवतः पार्श्वे कति पुस्तकानि सन्ति चत्वार पुस्तकानि सन्ति अस्तु मम पार्श्वे द्वे लेखन्यौ स्तः द्वे नेत्रे स्तः गुरु के भनेको यो गुरु तेस्रो भनेको नि गन्तीमा आउने हो र चतस्र भनेको चतस्र भनेको चार भनेको यो कुरो बुझ्नु भएन है अलिकति बुझिनु गुरु हेर्नु है गन्तीमा हैन भन्तीमा चतस्र आउने भयो कि हैन गुरु भन्तीमा हेर्नु हामीले संख्या गर्दा एकम द्वे त्रीणि चत्वारि इति गणना यो चाहिँ बुझियो अगाडिको र पछाडिको बुझ्यो 1 2 3 4 बुझियो अब एउटा केटो भन्नु पर्यो तपाईले हो एउटा बालक भन्नु पर्यो स्त्रीलिङ्गमा लगाएको चाहिँ बुझ्दिन गुरु सुन्नु न म अब भने फेरि एउटा बालक भन्नु पर्यो भने एकम बालकः भन्न चाहिँ पाइएन त्यहाँ एकः बालकः एउटा केटो हो संख्याको पनि लिङ्ग छ क्या यहाँ एकः एका एकम बुझ्नुभयो एउटी केटी भन्नु पर्यो भने एका बालिका फलम भन्दा एकम फलम एकै भनेको हो त्यो एककै तीनटा रूप भयो पुलिङ्ग स्त्रीलिङ्ग नपुंसक लिङ्ग तेस्रो भनेको चाहिँ 3 नम्बरको भनेको तीनटा भनेको गुरु तीसरा भनेको तीनवटी भनेको नि हजुर चतस्र भनेको चारवटा होइन चारवटी चतस्र भनेको चत्वारः भनेको चारवटा बुझ्नुभयो संख्याको पनि लिङ्ग भेद भयो संख्यानामपि लिङ्गम कति संख्यानाम 1 देखि लिएर 4 सम्म एकतः चत्वारि पर्यन्तानां संख्यानां व्यवहारे लिङ्गभेदः भवति एकः बालकः एका बालिका एकम फलम भनेको चाहिँ एकै हो तर व्यवहारमा एक एका एकम गुरु 1 देखि 4 सम्म भन्नु पर्यो भने के भन्ने 4 सम्म मात्र हो अरु 5 देखि चाहिँ एउटै हुन्छ गुरु 3 पञ्चबालकाः पञ्चबालिका पञ्चफलानि चत्वारि बालिकाः भन्न पाइएन हैन गुरु पाइएन चतस्र बालिका नै भन्नु गुरु 1 देखि 4 सम्म भनिन्छ नि देखि र सम्मको के भन्नु हामीले तः पर्यन्तम एकतः चत्वारि पर्यन्तम हिमालयतः समुद्र पर्यन्तम गच्छामः तः पर्यन्तम देखि सम्म ल स्पष्टम् इदानीम् अवगच्छन्ति संख्या 1 2 3 4 नै भनेको हो अस्माकम् उद्देश्यम् एकम द्वे त्रीणि चत्वारि भन्दा गणना चाहिँ पर्यन्त भनेको सम्म है गुरु हो तर त्यसको पनि संख्याको पनि लिङ्ग भेद हुन्छ है संस्कृतमा संस्कृत भाषायां संख्यानामपि लिङ्गगत भेदा एकतः चत्वारि पर्यन्तानां संख्यानां तत्र लिङ्गभेदः 1 देखि 4 सम्मको एउटा केटा एकः बालकः एउटी केटी एका बालिका एउटा फल एकम फलम स्पष्टम दुईटा बालक भन्नु पर्यो भने दौ बालकौ नपुंसकलिङ्गे द्वे बालिके संस्कृति भाषामा लिङ्गको पनि भेद हुन्छ भन्दाखेरि के भन्नुभयो गरे संस्कृतम भाषा लिङ्ग भेदम
संख्यानामपि लिङ्गभेदः संख्यानामपि लिङ्गभेदः संस्कृतभाषाः संस्कृतभाषायां तत्र पश्चात् श्रोतुं शक्यते संस्कृतभाषायां लिङ्गभेदः भवति संख्यानाम्। अस्तु, त्रयः बालकाः, तिस्रा बालिकाः, त्रीणि फलानि। इदानीं वाक्याभ्यासं कुर्मः। मम पार्श्वे एका संस्कृतं भाषायां लिङ्गभेदः भवति संख्याः। संज्ञानं। मम पार्श्वे एका लेखनी अस्ति, एका लेखनी अस्ति, एकम् उपनेत्रम् अस्ति। समीचीनम्। एकम् उपनेत्रम् अस्ति। एका कुञ्चिका अस्ति। भवतां पार्श्वे किं किम् अस्ति वदन्ति वा? मम वामे एकं सङ्गणकम् अस्ति। मम वामे हस्ते एकं सङ्गणकम् अस्ति। संख्यायाः प्रयोगं कृत्वा वाक्यानि वदन्तु। 1 देखि 4 सम्मको संख्या प्रयोग गरेर प्रयोगं कृत्वा वाक्यानि वदन्तु इदानीं भवन्तः। मम अग्रे त्रीणि लेखनी अस्ति। तिस्रः लेखन्यः सन्ति। लेखनी स्त्रीलिङ्ग। मम अग्रे तिस्रः लेखन्यः सन्ति। कति अङ्गुल्यः सन्ति वदन्ति वा? कति अङ्गुल्यः सन्ति अत्र? त्रीणि अङ्गुली। अङ्गुली कीदृशी? तिस्रः अङ्गुली स्त्रीलिङ्ग। नदी, गौरी, सखी, भगिनी, अङ्गुली। तिस्रः अङ्गुल्यः सन्ति। कति अङ्गुल्यः सन्ति? तिस्रः इदानीं एका अङ्गुली अस्ति। इदानीं द्वे अङ्गुली भनेको इकार आएको भएर स्त्रीलिङ्ग भएको गुरु यो हो। हजुर हो, दीर्घ इकारान्त है। गौरी, नदी, भगिनी, सखी इत्यादि दीर्घ इकारान्त स्त्रीलिङ्ग हुन्छ है। अस्तु, इदानीं तिस्रः अङ्गुल्यः सन्ति। इदानीं कति अङ्गुल्यः सन्ति? एकचोटि पाठ गरौँ हजुरहरूले। एकः एका एकम्, एकः एका एकम्, द्वौ द्वे द्वे, द्वौ द्वे द्वे, त्रयः तिस्रः त्रीणि, त्रयः तिस्रः त्रीणि। पढौँ उच्चारणं कुर्वन्तु। त्रयः तिस्रः त्रीणि, चत्वारि चतुर्ष चत्वारि, चत्वारः चतस्रः चत्वारि, द्वे द्वे, त्रय एक एकं, द्वौ द्वे द्वे, त्रय तिस्र त्रीणि, चत्वारि चतस्र चत्वारि, एकः एकं, द्वौ द्वे द्वे, त्रय तिस्र त्रीणि। यो हाम्रो जुन तत्वारसम्म मात्र लिङ्गभेद छ संख्यामा चाहिँ भन्नुभयो। त्योभन्दा अन्यमा चाहिँ हाम्रो संख्या जस्तो के हुन्छ नि? पञ्चबालकः, पञ्चबालिका, पञ्चफलानि, पञ्चकन्या, पञ्चकन्या, पञ्चयुवकाः। त्यहाँ पञ्चमा पनि भेद भएन, पञ्चा भएन। पञ्च भनेपछि सकियो। तर के अरे कन्यालाई चाहिँ पञ्चकन्या भन्छन्। कन्या भनेको विवाह नगरेको केटी, कुमार भन्छन् होइन। पञ्चकुमार भन्ने केटालाई चाहिँ पञ्चकुमारः, पञ्चकन्या, पञ्चमा केही लिङ्गभेद भएन है। मम ग्रामे पञ्चकन्या सन्ति। भवतः ग्रामे पञ्चकन्या सन्ति। अस्माकं ग्रामे चतस्रः कन्याः खेलन्ति। अहम् एककुमार अस्ति। 1 देखि 4 सम्म भन्दा एकतः चत्वारि पर्यन्तम्, एकतः चत्वारि पर्यन्तम्। अत्र अहं नियमं लिखामि। खेलन्ति वा क्रीडन्ति। खेलन्ति अपि भवति, खेलन्ति क्रीडन्ति। समीचीनम्। एकतः चत्वारि पर्यन्तं
ग्रन्थानां संख्यानां लिङ्गभेदः भवति इति नियमः विद्यते। अस्तु, कति वेदाः सन्ति वदन्ति वा? कति वेदाः सन्ति? चत्वारः सन्ति तेषां चत्वारः वेदाः सन्ति चत्वारः चत्वारः वेदाः सन्ति। चत्वारः। कति गुणाः सन्ति? गुणाः कति सन्ति वदन्ति वा? तिस्रः गुणः। तिस्रः गुणः न, त्रयः गुणाः सन्ति। त्रयः गुणाः सन्ति। अनि अब त 32 गुण मिलाउने भन्छ नि गुरु, यहाँ त 3 गुण भन्नु। त्यो 32 गुण छुट्टै हो, सत्त्वरजतमत्रिगुणं अस्तु। इदानीम् अत्र दृष्ट्वा वाक्यानि वदन्तु। चित्रे कति चित्रे? इदानीं चित्रे द्वे चित्रे। अङ्गुल्यः, अस्माकम् अङ्गुल्यः तत्र दशम अङ्गुल्यः। वदन्तु। मुखं 20 अङ्गुल्यः। एकं मुखम् अस्ति। कति नेत्रे? द्वे नेत्रे। कति दिवसाः? 26 दिवसाः। कति दिवसाः सन्ति? 7 दिवसाः सन्ति। षड्विंशति दिवसाः। अत्र प्रश्न पश्यन्तु। अत्र षड्विंशति दिवसाः सन्ति। कति करवस्त्राणि सन्ति? कति करवस्त्राणि? 28 करवस्त्राणि। 28 करवस्त्राणि। करवस्त्रं भनेको रुमाल। करवस्त्रम भनेको रुमाल। रुमाल। 28 करवस्त्राणि सन्ति। 28 वटा रुमालहरू छन्। करवस्त्रम भनेको रुमाल। दिवसा भनेको के हो गुरु? दिन। दिवस भनेको दिन। 200 दन्ताः। मुखे कति दन्ताः सन्ति? 230 दन्ताः सन्ति। वदन्तु। अत्र 32 दन्ताः। 32 कति स्तम्भाः सन्ति? 33 स्तम्भाः। 30 कि 30 गुरु? 30 3 की त्रय गुरु? 30 एवं समीचीनम्। अस्तु। 230 कति स्तम्भाः सन्ति वदन्तु? 33 स्तम्भाः सन्ति। कति सोपानानि सन्ति? 34 सोपानानि सन्ति। 34 सोपानानि सन्ति। कति ग्रन्थाः सोपानानि? 38 ग्रन्थाः सन्ति। कति लेखन्याः सन्ति? 240
द्वे चत्वारिंशत् चतुर्त्रिंशत् द्विचत्वारिंशत् लेखन्याः सन्ति द्विचत्वारिंशत् लेखन्याः सन्ति 40 लेखन्यः सन्ति समीचीनं इदानीं वदन्तु अष्टात्रिंशत् ग्रन्थाः एकं अष्टात्रिंशत् एकः पत्रिका पत्रिका त्रीणि फलानि व्यञ्जनानि चत्वारि व्यञ्जनानि व्यञ्जन नपुंसक लिङ्ग हो कि व्यञ्जनानि नपुंसकलिङ्गे अस्ति चत्वारि पर्णानि अष्टपर्णानि पञ्च पाञ्चालिकाः पञ्चालिका चतुस्सप्ततिः त्रीणि फलानि 80 छात्राः 82 चत्वारि व्यञ्जनानि 50 शिक्षिकाः 87 पर्णानि अष्टपर्णानि पर्णानि भनेको पातहरू पत्रं पर्णानि पातहरू छन्दांसि यस्य पर्णानि यस्तं वेदश वेदवित् भगवद्गीतायां पर्णानि पातहरू चतुर्नवति के भन्छ बरु 90 चतुर्नवति विद्युत दीपाः भनेको बल्ब बिजुलीबाट बल्ने क्या बल्ब समीचीन विद्युत दीपा भनेको बल्ब विद्युत दीपाः कति विद्युत दीपाः चतुर्नवति विद्युत दीपाः कति घटाः सन्ति वदन्तु चतुश्चत्वारिंशत् घटाः सन्ति चतुश्चत्वारिंशत् घटाः कति घटाः चतुश्चत्वारिंशत् पास्लिकाः भनेको के गुरु पास्लिकाः सूत्र अस्ति 5 अष्टचत्वारिंशत् 1 3 4 8 5 लोकयानानि एकं त्रीणि चत्वारि अष्ट पञ्च पाञ्चालिकाः खेलौ न भवतः गृहे कति चमसाः सन्ति वदन्तु चमसा भनेको चम्ची भवतः गृहे कति चमसाः सन्ति मम गृहे 14 चमचाः सन्ति कति चषकाः सन्ति चषकः भनेको ग्लास कति चषकाः सन्ति कति चमसाः मम गृहे 10 चषकाः सन्ति अत्र दृष्ट्वा उत्तरं वदन्तु अत्र संख्या लिखिता अस्ति संख्यायाः उल्लेखं कृत्वा उत्तराणि वदन्तु समीचीनं 4 मम गृहे 11 चषकाः सन्ति 11 चषकाः सन्ति द्रोण्य भनेको बाल्टी द्रोणी भनेको बाल्टी द्रोण्यः बहुवचने बाल्टीहरू द्रोण्यः बाल्टीहरू द्रोणी समीचीनं द्रोणी अस्तु शब्दहरूको अर्थ कति इष्टिकाः सन्ति इष्टिका ईटा चित्रपटकोशं पठन्तु भवन्तः आलस्यं न कुर्वन्तु समीचीनम् अलसी नगर्नु होला चित्रपटकोशं दिवसे एकवारं पाठं कुर्वन्तु आलस्यं न कुर्वन्तु अस्तु कति नारङ्गफलानि सन्ति 270 नारङ्गफलानि सन्ति नारङ्गफलं भनेको सुन्तला नारङ्गफलानि सन्ति सुन्तला कति जम्बीराणि सन्ति 870 जम्बीरम् अमिलो ज्यामिर अमिलो कति जम्बीराणि सन्ति 870 कति स्थालिकाः सन्ति
81 81 पिशालिका कति दर्पणाः सन्ति 83 कति दीपाः सन्ति 84 दीपाः सन्ति समीचीनं कति व्याघ्राः सन्ति 70 अस्तु व्याघ्र भनेको बाघ हो गुरु व्याघ्र भनेको बाघ है व्याघ्र भने के रे? बाघ व्याघ्र कति पिपीलिकाः सन्ति 10 पिपीलिका 10 पिपीलिका भनेको के गुरु कमिला पिपीलिका कमिला चित्रपदकोशं पठतु तत्रैव अस्ति कति लोकयानानि सन्ति 12 लोकयानानि दीपाः भनेको बत्ती थालिका भनेको के हो? थालिका थाल व्यञ्जन द्रोण्य भने गुरु के हो द्रोण्य पन्न सफा लाने तिष्ठतु अहं लिखामि अत्र समीचीनं गुरु पन्न सफा लाने भने के हो? पनसफल भनेको कटहर अनारस भुइँकटहर है र ततः एव लिखामि पनसफलम भनेको भुइँकटहर ल द्रोणी भनेको बाल्टी अग्रे किं न अवगच्छन्ति अस्तु लोकयानानि कमिलाहरू लोकयानम भनेको बस गाडी लोकयानम भनेको बस गाडी चक्रपथे लोकयानम चलति द्रोण्य भनेको बाल्टी लेखेँ मैले यहाँ बाल्टी त नि मैले त खाली बिर्सिरहेको द्रोण्य बहुवचन है विद्युत दीपा भनेको गुरुदेव बल्ब बिजुलीको बत्ती व्यञ्जनानि भनेको गुरुदेव व्यञ्जनानि भनेको परिकारहरू पणानी भनेको के हो गुरु? पणानी पानस फलम ददामि पर्णानी भनेको पातहरू पत्राणी पञ्चालिका भनेको पर्णानी भनेको खेलौनाहरू पञ्चालिका भनेको खेलौनाहरू नारङ्ग फलानी अस्तु लगा हैन म भन्दा अगाडि ड्याडी माउ ड्याडीहरू म भन्दा पछि आउनुभएको छाया पानी भनेको चित्रहरू नि चित्रहरू यहाँ चित्र फोटा भन्नु मिल्दैन फोटाहरू चित्रहरू है अस्तु अद्यतन भवतां गृहकार्यं किं संख्यारटनं संख्यास्मरणं समीचीनं गुरु छायालाई त बिम्ब पनि भनिन्छ हैन र प्रतिबिम्ब अस्तु संख्यानां स्मरणं बिम्ब प्रतिबिम्ब गुरुजी 2080 साललाई के भनिन्छ? छाया इति बिम्ब 2080 साल
द्विसहस्राशीतितमवर्षः 2080तमवर्षः अत्र भनेको 1000 अस्तु अद्य सुभाषितं पठामः समीचीनं किं सुभाषितं पठामः संख्या सम्बन्धितो एकं दशशतं चैव एतदेव पठन्तु अद्य स्वरं स्मरन्तु समीचीनं सुभाषितं श्लोकं पठन्तु स्मरन्तु च अत्रैव सुभाषितम् अस्ति एतदेव अद्यतन सुभाषितम् आजको सुभाषितं यही भयो है तत्र पश्यन्तु एकं दश शतं सहस्रम् अयुतं लक्षं नियुतं कोटिः अर्बुदं वृन्दं खर्वः निखर्वः शङ्खः पद्मः सागरः अन्त्यं मध्यम परार्धम धर्म अझ एउटा जिरो थप्यो भने के हुन्छ हजुर धर्म पनि अझ एउटा जिरो थपिदियो भने खै के हुन्छ त्यो चाहिँ अब शोधको विषय हो रिसर्च गर्नु होला परियालजी अंग्रेजीमा नेपालीमा के भनिन्छ जानन्ती ती गुरु नजानन्ती परार्ध चाहिँ हुँदैन है परार्ध पर्यन्त एकबाट परार्ध पर्यन्तम संख्या भवति परार्ध पर्यन्तम अनन्तम गुरु एकं दशम चैव अहम वदामि माइक अफ गर्नुस् एकछिन अनि हजुरहरुको म फेरि सुन्छु है अब यो 1 देखि परार्धसम्मको संख्या एकतः परार्ध पर्यन्तानां स्मरणं मात्र यदि 1 0 अपति तो 10 परार्धम 10 दश सहस्रम कति सहस्रम दश परार्धम इति पुनः एकं द्विकृत्वा कुर्वन्तु चिन्ता मास्तु एकं दशशतं चैव सहस्रमयुतं तथा लक्षं च नियुतं चैव कोटिरर्बुदमेव च वृन्दं खर्वो निखर्वश्च शङ्खः पद्मश्च सागरः अन्त्यं मध्यं परार्धं च दशवृद्ध्या यथाक्रमम् एकं दशशतं चैव सहस्रमयुतं तथा लक्षं च नियुतं चैव कोटिरर्बुदमेव च वृन्दं खर्वो निखर्वश्च शङ्खः पद्मश्च सागरः अन्त्यं मध्यं परार्धं च दशवृद्ध्या यथाक्रमम् एवं रीत्या श्लोकं तत्र वक्तुं शक्यते श्लोकद्वारा 1 देखि परार्ध पर्यन्तानां संख्यानां स्मरणं कुर्मः समीचीनम् अस्तु क्रमेण श्लोकान् वदन्तु क्रमेण आनन्देन शनैः शनैः श्लोकान् वदन्ति वा भवन्तः एकं दशशतं चैव सहस्रमयुतं तथा लक्षं च नियुतं तथा गुरु गयो सिन्सियर गयो एकं दशशतं चैव सहस्रमयुतं तथा लक्षं च नियुतं चैव कोटिर्बुद्धमेव च वृन्दं खर्वो निखर्वश्च शङ्खः पद्मश्च सागरः अन्त्यं मध्यं परार्धं च दशविद्या यथाक्रमम् एकं दशशतं चैव सहस्रमयुतं तथा लक्षं च नियुतं चैव कोटिरर्बुदमेव च वृन्दं खर्वो निखर्वश्च शङ्खः पद्मश्च सागरः अन्त्यं मध्यं परार्धं च
दशविद्या यथा कर्मम् बिन्दं खर्वो एकं दशशतं चैव सहस्रमयुतं तथा लक्ष्यं च नियुतं चैव कोटिरर्बुदमेव च वृन्दं खर्वो निखर्वश्च शङ्खपद्मस्य सागरः अन्त्यं मध्यं परार्धं च दशवृद्ध्या यथाक्रमम् एकं दशशतं चैव सहस्रमयुतं तथा लक्ष्यं च नियुतं चैव कोटिरर्बुदमेव च वृन्दं खर्वो निखर्वश्च शङ्खपद्मश्च सागरः अन्त्यं मध्यं परार्धं च दशवृद्ध्या यथाक्रमम् एकं दशं शतं चैव सहस्रयुतं तथा लक्ष्यं च नियुतं चैव कोटिरर्बुदमेव च वृन्दं खर्वो निखर्वश्च शङ्खं पद्मश्च सागर अन्त्यं मध्यं परार्ध च दशवृद्ध्या यथाक्रमम् एकं दशशतं चैव सहस्रयुतं तथा लक्ष्यं च नियुतं चैव कोटिरर्बुदमेव च वृन्दं खर्वो निखर्वश्च शङ्खपद्मश्च सागर अन्त्यं मध्यं परार्ध च दशवृद्ध्या यथाक्रमम् एकं दशशतं चैव सहस्रमयुतं तथा लक्ष्यं च नियुतं चैव कोटिरर्बुदमेव च वृन्दं खर्वो निखर्वश्च शङ्खः पद्मश्च सागरः अन्त्यं मध्यं परार्धं च दशवृद्ध्या यथाक्रमम् एकं दशं शतं चैव सहस्रं युतं तथा च नियुतं चैव कोटिरर्बुदमेव च वृन्दं खर्वो निखर्वश्च शङ्खपद्मश्च सागरः मध्यं परार्धं च दशवृद्ध्या यथाक्रमम् एकं दशशतं चैव सहस्रयुतं तथा लक्ष्यं च नियुतं चैव कोटिरर्बुदमेव च यथाक्रमम् होस् किरा छ नि वृन्दं खर्वो निखर्वश्च शङ्ख यथाक्रमम् भन्ने है यथाक्रमम् अन्त्यं मध्यं परार्धं च दशवृद्ध्या यथाक्रमम् वृन्द खर्वो निखर्वं शङ्ख पद्मश्च सागरः अन्त्यं मध्यं परार्धं च दशवृद्ध्या यथाक्रमम् गुरु के गर्यो पद्मश्च सागरः पद्मश्च एकं दशशतं चैव सहस्रारमयुतं तथा एकं दशशतं चैव सहस्रामयुतं तथा लक्ष्यं च नियुतं चैव कोटिरर्बुदमेव च वृन्दं खर्वो निखर्वश्च शङ्खः सागरः अन्त्यं मध्यं परार्ध च दशवृद्ध्या यथाक्रमम् एकं दशशतं चैव सहस्रमयुतं तथा लक्ष्यं च नियुतं चैव कोटिरर्बुदमेव च वृन्दं खर्वो निखर्वश्च शङ्ख पद्मश्च सागर
अन्त्यं मध्यं परार्धं च दशवृद्ध्या यथा क्रमम्। अस्तु एतावत् कुर्मः। अद्यतनपाठे भवतां तत्र सङ्ख्यायाः स्मरणं, सङ्ख्यायाः पाठः तथा च एउटा कुरा सोध्न पर्ने थियो कि तपाईँलाई। ए वदतु, पृच्छतु। एउटा त्यो नेपालीको उल्था गर्न पर्ने थियो कि के भन्दाखेरि चाहिँ म युद्ध भूमिमा जवान जस्तै भाग्यसँग लडिरहे भन्दाखेरि चाहिँ के भन्न पर्छ संस्कृतमा? अहम युद्धक्षेत्रे सैनिकैव युद्धरतोऽस्मि। फेरि एकचोटि भनिदिनु त गुरु। अहम युद्धक्षेत्रे सैनिकैव। ज्योतिषजी पनि बस्नु हुँदो रहेछ। ज्योतिषजीलाई त संस्कृत आउँछ होइन? अहम युद्ध क्षेत्रे सैनिकः इव सैनिकः इव युद्धरतः अस्मि। युद्धरतः अस्मि। अस्मि। भवतां सर्वेषां कल्याणं भवतु। संख्यानां स्मरणं कुर्वन्तु, अभ्यासं कुर्वन्तु। जयतु संस्कृतं, जयतु नेपालदेशः, जयतु प्राणनाथः। नमो नमः। शुभरात्रि। सुरत अरू त ठिकै, यो चले धेरै ठाउँमा झुक्काउने रहेछ।
Thank you.